नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम गोविन्दा गोविन्द हिरण्याक्षे पोत्री प्रवरवपुषा देवभवता हतेशूकक्रोध हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमरारातिसदसि प्रतिज्ञामातेने ते ने तव किलवधार्थम् मधुरिपो विधातारम् घोरम् स तपसि त्वा न चिरतः पुरः साक्षात्कुर्वन् सुरनर मृगाधैरनिधनम् वरम् लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रात् अहरत दिवम् त्वामगणयन् निहन्तुम् त्वाम् भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्त दधित हृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातम् मत्वा स खलु निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेरधिगत भवद्भक्ति महिमा स वै जात्या दैत्य शिशुरपि समेत्य त्वै रतिम् गतस्त्वद्भक्तानाम् वरद परमोदाहरणता सुरारीणाम् हास्यम् तव चरणदास्यम् निजसुते सुते स दृष्ट्वा दुष्टात्मा गुरुविरशिशिक्षच्चिरममुम् गुरुप्रोक्तम् चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वम् तव चरणभक्तैव ववृधे अधीतेषु श्रेष्ठम् किमित परिपृष्टेऽथ तनये भवद्भक्तिम् वर्या अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनश नगर हारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वा किमपि किमपि न निपीडाम ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये सपनुरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वस्तुति परम् वृषान्ध कुलहतककस्ते कुलहतकस्ते बलमिति बलम् मे वैकुण्ठः तव च जगताम् चापि स बलम् स एव त्रैलोक्यम् सकलमिति धीरोऽयमगधीत् अरे क्वासौ क्वासौ सकल जगदात्मा हरिति प्रभिन्ते स्म स्तम्भम् चलितकरवालोदिति सुतः अतः पश्चाद्विष्णु न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवन पुरवासिन्दृडय मा नारायणाखिल भगवन् नमस्ते सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा गोविन्द